नमः शिवाय। अथ श्री मृत्युसञ्जीवनं स्तोत्रम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृत्युसञ्जीवनं नाम्नां कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद्दुह्यतरं शुभं महादेवस्य कवचं मृत्युसञ्जीवनामकम्। समाहितमना भूत्वा शृणुष्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्या सदावतु। खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः रक्षोरूपी महेशो नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्वरत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मा सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा शङ्करः पातु सर्वदा। खड्गाम्भयकरस्थो नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु। शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्या पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्ये सर्वलोकेश त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिका मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरूपातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्या भवः पातु सुतात्मनः। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः।
एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे शृणुया नित्यं श्रावयेत्सु समाहितः स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तं सौजयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इहलोके परत्र च सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः अजरारमणो भूत्वा सदा षोडशवर्षिकः विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्याद्दुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्या सदावतु खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः रक्षोरूपी महेशो मा नैऋत्यां सर्वदावतु पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मा सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा खड्गाम्भयकरस्थो मा नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु शूलाभयकरः सर्व विद्यानामधिनायकः
ईशानात्मा तथैशान्या पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्ये सर्वलोकेश त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिका मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरु पातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्या भवः पातु सुतात्मनः। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठे शृणुया नित्यं श्रावयेत्सु समाहितः। स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तं सौजयति सर्वदा। अणिमादिगुणैश्वर्य लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं। युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इहलोके परत्र च। सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः। अजरारमणो भूत्वा सदा षोडशवर्षिकः। विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्नां कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं
गुह्याद्दुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमना भूत्वा शृणुष्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्या सदावतु खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः रक्षोरूपी महेशो नैऋत्यां सर्वदावतु पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मा सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा शङ्करः पातु सर्वदा खड्गाम्भयकरस्थो नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्या पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्ये सर्वलोकेश त्रिनेत्रो लोचनेवतु भ्रूर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिका मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वा मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरूपातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भार्या भवः पातु सुतात्मनः मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे शृणुया नित्यं
श्रावयेत्सु समाहितः स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तं सौजयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकम् युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अच्छयं लभते सौख्यम् इह लोके परत्र च सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः अजरारमणो भूत्वा सदा षोडशवर्षिकः विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्याद्दुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमना भूत्वा शृणुष्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्या सदावतु खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः रक्षोरूपी महेशो नैऋत्यां सर्वदावतु पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मा सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा शङ्करः पातु सर्वदा खड्गाम्भयकरस्थो नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्या पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्ये सर्वलोकेश
त्रिनेत्रो लोचनेवतु भ्रुर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिका मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वा मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भार्या भवः पातु सुतात्मनः मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे शृणुया नित्यं श्रावयेत्सु समाहितः स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तं सौजयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इहलोके परत्र च सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः अजरारमणो भूत्वा सदा षोडशवर्षिकः विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्याद्दुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा
वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्या सदावतु। खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः रक्षोरूपी महेशो नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मा सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा शङ्करः पातु सर्वदा। खड्गाम्भयकरस्थो नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु। शूलाभयकरः सर्वविद्यानामधिनायकः ईशानात्मा तथैशान्या पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्ये सर्वलोकेश त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिका मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः। नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः। कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु ममोरुपातु भैरवः। जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरिशः पातु मे भार्या भवः पातु सुतात्मनः। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठे शृणुया नित्यं श्रावयेत्सु समाहितः। स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन।
कालमृत्युमपि प्राप्तं सौजयति सर्वदा। अणिमादिगुणैश्वर्य लभते मानवोत्तमः। युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकम्। युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यम् इहलोके परत्र च। सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः। अजरारमणो भूत्वा सदा षोडशवर्षिकः। विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान्। तस्मादिदं महागोप्यं कवचं समुदाहृतं। मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम्। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं। मृतसञ्जीवनं नाम्नां कवचं प्रजपेत् सदा। सारात् सारतरं पुण्यं गुह्याद्दुह्यतरं शुभं। महादेवस्य कवचं मृतसञ्जीवनामकम्। समाहितमना भूत्वा शृणुष्व कवचं शुभं। श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेवनिसेवितः। मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः। सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः। यमरूपी महादेवो दक्षिणस्या सदावतु। खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः। रक्षोरूपी महेशो नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्व रत्नाकरनिसेवितः। वरुणात्मा महादेवः पश्चिमे मा सदावतु। गदाभयकरः प्राणनायकः सर्वदा गतिः। वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। खड्गाम्भयकरस्थो नायकः परमेश्वरः। सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु। शूलाभयकरः सर्वविद्यानामधिनायकः। ईशानात्मा तथैशान्या पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्ये सर्वलोकेश त्रिनेत्रो लोचनेवतु। भ्रूर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वा मे दक्षिणामूर्तिर्दन्तान् मे गिरिशोऽवतु।
मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरुपातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भार्या भवः पातु सुतात्मनः मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे शृणुया नित्यं श्रावयेत्सु समाहितः स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तं सौजयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अच्छयं लभते सौख्यम् इह लोके परत्र च सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः अजरारमणो भूत्वा सदा षोडशवर्षिकः विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम्ना कवचं प्रजपेत् सदा सारात् सारतरं पुण्यं गुह्याद्दुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकम् समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतद्दिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेवनिसेवितः मृत्युञ्जयो महादेवः प्राप्त्यां मा पातु सर्वदा दधानः शक्तिमभयां त्रिमुखं षड्भुजः प्रभुः सदाशिवोऽग्निरूपी माग्नेय्या पातु सर्वदा
अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपी महादेवो दक्षिणस्या सदावतु खड्गाम्भयकरो धीरो रक्षो गणनिसेवितः रक्षोरूपी महेशो मा नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वा रत्नाकरनिसेवितः वरुणात्मा महादेवः पश्चिमे मा सदावतु गदाभयकरः प्राणनायकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा खड्गाम्भयकरस्थो मा नायकः परमेश्वरः सर्वात्मान्तरदिग्भागे पातु मां शङ्करः प्रभु शूलाभयकरः सर्वा विद्यानामधिनायकः ईशानात्मा तथैशान्या पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपे विश्वात्माथः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्ये सर्वलोकेश त्रिनेत्रो लोचनेवतु भ्रूर्युग्मं गिरिशः पातु कर्णौ पातु महेश्वरः नासिका मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वा मे दक्षिणामूर्तिर्दन्तान्मे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रस्तनौ पातु उदयं जगदीश्वरः नाभिं पातु विरूपाक्षः पार्श्वौ मे पार्वतीपतिः कटद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु ममोरु पातु भैरवः जानुनी मे जगद्धर्ता जङ्घे मे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरिशः पातु मे भार्या भवः पातु सुतात्मनः मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः सर्वाङ्गं मे सदा पातु कालकालः सदाशिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम्ना महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे शृणुया नित्यं श्रावयेत्सु समाहितः स कालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा यदा सृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तं सौजयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदम् अष्टाविंशतिवारकं युद्धमध्ये स्थितः शत्रु सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि
क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यम् इहलोके परत्र च सर्वव्याधिर्विनिर्मुक्तः सर्वरोगविवर्जितः अजरारमणो भूत्वा सदा षोडशवर्षिकः विचरत्यखिलान् लोकान् प्राप्यं भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना देवतैरपि दुर्लभम् इति वसिष्ठकृत मृतसञ्जीवनं कवचं स्तोत्रम्।